अन्तिमकक्षायाः सर्वेषां हार्दं स्वागतम्। गुरुरेव गतिः गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। ब्रवीमि संस्कृतं वाचा, ध्यायामि संस्कृतं हृदा, कुर्वे सेवाञ्च कायेन वन्दे संस्कृतमातरम्। यो नरः संस्कृतव्योम्नि ह्यालयं रमते मुदा, संस्कृतिं चैव संस्कारं विन्दते नात्र संशयः। अद्य समारोपसमारम्भः अस्ति। उपस्थितेभ्यः सर्वेभ्यः हार्दं स्वागतम्। अद्य सुदिनं कस्मादिति चेत् अस्माभिः सह समुपस्थितः अस्मदीयः श्री आनंद विश्वनाथन महोदयः। तस्मै वाक्कुसुमैः स्वागतं व्याहरामि। नमस्ते महोदय। धन्यवादः। तथैव एतावन्तानि दिनानि सरलतया, सुलभतया, सुललितया च सुभाषितानि बोधितवत्यै श्रीमती नागरत्न हेगडे भगिनी अपि हार्दं स्वागतं व्याहरामि। धन्यवादः भगिनी। आनंद महोदय स्वागतम्। अधुना मुख्यातिथिं सम्प्रार्थये अस्माकं मार्गदर्शनं करोतु इति। ततः पूर्वं किञ्चित् वक्तुम् इच्छामि। श्री आनंद विश्वनाथन महोदय बेंगलुरुनगरस्थे प्राचीन इतिहास संस्कृति संशोधन संस्थाने भारतीय खगोलशास्त्रे संशोधकः अस्ति। दर्शन काव्य संगीतादीनां भारतीय शास्त्राणां छात्रो वर्तते। नित्य संस्कृताख्यां सन्नं चालयति, यत्र इतिहास पुराण काव्यादि ग्रन्थाः अधीयन्ते। ततः परं अस्मिन् व्योम्नि मध्ये लीलावती इति कोर्स् अपि सः स्वीकृतवन्तः। स्वागतं महोदय। धन्यवादः। मया किं चिन्तितं, सुभाषितानि पाठितानि यद्यपि, अतः सुभाषितानां विषये तु सामान्यपरिचयः स्यात् इति। अतः तत् मम मनसि एवम् आसीत्, अध्ययन अध्यापन विषये एव भवतु इति किञ्चित् दशसु निमेषेषु। येषु दिनेषु किमस्ति, सर्वे प्रथमस्तराद् आरभ्य प्रायः 4 परीक्षाः लिखन्ति, किन्तु ततः परं किम् इति यदा प्रश्नः उदेति तदानीं विच्छित्तिः जायते। समयाभावाद्वा अथवा एतत् कठिनं, इतः परं वयं गन्तुं न शक्नुमः, एवं भिन्नकारणानि स्युः। किन्तु यदि इदम् आन्दोलनं किञ्चित् अग्रे सारणीयम् अस्माभिः, तर्हि सर्वैरपि चिन्तनीयम्, अस्तु एतावत् पर्यन्तं पठितं, किं करणीयम्? अध्यापनम् एकम्, अध्ययनम् अध्यापनम् इत्युक्ते अहं किं प्राप्नोमि, अहं किं दास्यामि, एतत् अंशद्वयमेव अहं वक्तुम् इच्छामि। किं प्राप्स्यामि इत्यत्र धर्मः अथवा धर्मार्थकामाः, मोक्षः अपि, एतत् सर्वं पुरुषार्थाः प्राप्यन्ते, तावत् पर्यन्तमपि वक्तुं शक्यते। काव्याध्ययने 6 प्रयोजनानि सन्ति इति एवं प्रसिद्धमपि अस्ति। अतः किं प्राप्यते इति तत्र अधिकशङ्का न स्यात् प्रायशः, किन्तु किं करिष्यामः, अस्माकं योगदानमपि किमपि भवेत्, यतोहि ततः एव वर्धते। केवलं वयम् एवं प्राप्तवन्तः अनन्तरं किमपि न क्रियते चेत् तत्र तावदेव ततः नश्यति इति। अध्यापनम् एकः मार्गः, किन्तु इदानीं 10 दिनशिबिरं कृतम् अथवा एका कक्षा आसीत्, तत्र अहं छात्रः आसम्, ततः परमेव अहं गत्वा कुत्रचित् पाठयामि, तत्तु न सम्भवति। यतोहि अस्माकं किञ्चित् दार्ढ्यं भवेत्, स्पष्टता भवेत्।
अतः प्रप्रथमम् अध्ययनम् इतोपि अग्रे वर्धनीयम्। काव्यानि पठनीयानि, सुभाषितानां कश्चित् स्तरः भवति, अनन्तरम् इतिहासपुराणानि एकस्मिन् स्तरे, अग्रे काव्यानि, तत्रापि कालिदासकाव्यानि, अनन्तरम् अन्यकाव्यानि, नाटकानि, एवं किञ्चित् अध्ययनं कृत्वा अस्माकं भाषावृद्धिर्भवेत्। तद् युगपद् मेलनानि सन् भवेयुः, तत्र भागं वहामः, अन्यकार्याणि कुर्मः, पाठने कथम् अस्माकं सौष्ठवं भवेदिति विचिन्त्य तावत् पर्यन्तं गन्तव्यम्। अनन्तरं पाठनीयं। 10-दिनशिबिरपाठने एव कौशलं किञ्चित् आवश्यकम् इति अहं चिन्तयामि। सामान्यतया इदानीं तत्र गत्वा एकं स्यूतं स्थापयित्वा तत्र स्यूतः वा स्यूतं वा इति यदि अध्यापकस्य एव शङ्का जायते तत् सम्यक् न भवति। अतः तादृश दृढाभ्यासः करणीयः अध्ययनसमये, अध्ययनगोष्ठ्यां, किन्तु अनन्तरम् अध्यापनाय अपि सुकरं भवति, प्रयोजनकरं भवति। तद्विहाय केचन न्यूनातिन्यूनं केचन वा अग्रे गच्छेयुः इति मम सर्वदा तथा आशा अस्ति। किन्तु भवत्सु अपि अहम् एतस्य अर्थं ज्ञातुम् इष्टवान्, अतः अत्र मया आगतं। तावत् तत्रैव समाप्तिर्मास्तु। अग्रे किं कर्तुं शक्यते इत्युक्ते, यदि इतोपि अग्रे अध्ययनादिकं क्रियते, ग्रन्थरचनाः, कथालेखनं, कथाश्रावणम् एव न, कथालेखनं, ग्रन्थानामेव लेखनमपि शक्यते, काव्यानां लेखनं शक्यते। यदि तावत् न शक्यते, कथागुच्छस्य लेखनं शक्यते। अहम् एकस्मिन् केन्द्रे, प्राचीन इतिहास संस्कृति संशोधन केन्द्रे अस्मि इति, अत्र JP नगरे अस्ति। कस्यापि इच्छा अस्ति चेत् कृपया आगच्छन्तु अत्र दर्शनार्थं। किं कार्यं प्रचलति इत्यपि वक्तुं पारयामः। अत्र 500 जनाः वयं स्मः। एवं शास्त्राणि बहूनि सन्ति, प्राचीनग्रन्थाः लभ्यन्ते, किन्तु आधुनिककाले तेषाम् अध्ययनमपि दुष्करं न जायमानमस्ति। तदेकम्। अध्ययनं क्रियते चेदपि तदग्रे नेतव्यं संस्कृतभाषया इति प्रज्ञा नास्ति। उदाहरणम् एकं वच्मि। सङ्गीतशास्त्रे मम रुचिर्वर्तते, अहं वैणिकोऽप्यस्मि। तत्र सङ्गीतशास्त्र अध्ययनमेव संस्कृतमाध्यमेन न क्रियते एषु दिनेषु। सङ्गीतरत्नाकरः अस्ति, रागविबोधः अस्ति, एवं वेङ्कटमखिनः चतुर्दण्डी प्रकाशिका अस्ति, नाट्यशास्त्रम् अस्ति इति वयं वदन्तः स्मः। किन्तु मूलं केनापि पठ्यते वा? तत्र तथा अध्ययनम् अध्यापनं क्रियते वा? अस्तु, तद् न क्रियते चेदपि नूतनशास्त्रं किमर्थं संस्कृतेन न रच्यते? काचित् बालिका आगता, मया संस्कृतेन लेखनीयम् इति अहम् उक्तः। तदानीं मया उक्तम्, अस्तु प्राचीन खगोलशास्त्रविषये लिख्यताम् आदौ, वैज्ञानिकविषयेषु लेखाः अतिविरलाः, अतः लिख्यताम्। सा अपि अलिखत्, उत्तमम् आसीत्। वेदाङ्गविषये प्रथमं लिखित्वा अनन्तरं ज्योतिषविषये लिखित्वा एवम् अग्रे सारितम्। अनन्तरं मम वैयक्तिकरुचिः अस्ति सङ्गीतशास्त्रे इति तया उक्तम्। अस्तु साधु, तर्हि कस्मिंश्चित् विषये, इदानीं हिन्दुस्तानी कर्णाटकसङ्गीतयोः तुलनात्मकम् अध्ययनं तथा भवतु, अथवा एकस्य रागस्य विषये, रागलक्षणं किं, तत्र विद्यमानकृतयः काः, तस्मिन् विषये, अथवा स्वरप्रस्तारविषये किमपि लेखितुं शक्यते इति यदि आरब्धं, तदानीमेव ज्ञातं संस्कृतमाध्यमेन प्रायशः न सन्त्येव लेखाः सङ्गीतशास्त्रे। तर्हि किं करणीयं? प्राचीनग्रन्थानां पठनं कृतम्, अनन्तरं मया नूतन कश्चन कोशः तत्र दत्तः, रघुवीरस्य कोशः। तत्र कानिचन पदानि आसन्। वयलिन् इति एकं पदमस्ति। वयलिन् लेखनीयं चेत् किं? वयलिन् एव लेखनीयं, किन्तु तस्मिन् कोशे वीणिका इति एकं पदं सृष्टमासीत्। अतः नूतनलेखानां सर्जनमेव नास्ति बहुषु शास्त्रेषु। यत्र विषयः विद्यते तेषु अपि आङ्ग्लमाध्यममेव सम्पूर्णतया जातम् इत्यतः तत्र इतोपि अग्रे व्यवहाररीत्या अन्यरीत्या अपि भाषायाः ह्रासः अथवा अप्रगतिः इति एव वक्तव्यम्। अतः मम निवेदनं तावदेव अस्ति यत् अध्ययनं सुष्ठु कुर्वन्तु,
सरलमानकसंस्कृतं तावदेव तत् पर्याप्तं तथा मास्तु, अग्रे गच्छन्तु, काव्यानाम् अध्ययनं कुर्वन्तु, अनन्तरं काव्यशास्त्रस्य किञ्चित् अध्ययनं भवतु। यदि अभिमतं शास्त्रम् इष्टं शास्त्रं वेदान्तम् अस्ति अथवा न्यायशास्त्रम् अस्ति तदपि क्रियतां, चिन्ता नास्ति। युगपद् अन्य लेखाः अपि भवन्तु लौकिकविषयेषु अपि विषयाणाम् अपि, तत्र कोशनिर्माणकार्यं क्वचित् तत्र तत्र प्रचलति, सम्यक् नास्ति। वयमेव इतोपि अग्रे सरामः अथवा सारयामः चेत् वरम् इति साक्षात् गम्भीरतया एतस्याः भाषायाः प्रगतिः भवतु। एतावत् पर्यन्तं संस्कृतभारत्या कृतम्, इदानीं व्योम पाठशालातः अपि उत्तमकार्यं प्रचलति। अग्रे अध्ययनाय अपि व्योम पाठशालातः सामग्री बहु लभ्यते, तदपि भवन्तः स्वीकर्तुं शक्नुवन्ति। किन्तु तदुत्तरं कृपया तदूर्ध्वं किं करणीयम् इति गाढविचारं कृत्वा कमपि अथवा एकं क्षेत्रं, किमपि एकं क्षेत्रं वा अधिकृत्य तत्र इतोपि अग्रे योगदानादिकं भवतु इति प्रार्थये। यदि अन्य प्रश्नाः सन्ति तदाधारीकृत्य उत्तरं दातुं यथाशक्ति प्रयतिष्ये, किन्तु मम मनसि यदासीत् तदहम् अवदं तावदेव, यतोहि सुभाषितद्वारा इदानीम् अत्र प्रवेशो जातः इत्यतः। एवम् उक्त्वा अहं विरमामि। यदि अवकाशः अस्ति एकः प्रश्नः अथवा प्रश्नद्वयम् अस्ति चेत् उत्तरं दातुं शक्नोमि। किमपि अस्ति चेत् चैट् मध्ये अपि प्रेषितुं शक्यते, अथवा अत्र रेस् हैण्ड् अस्ति तदपि कर्तुं शक्नुवन्ति। यदि संस्कृतेन प्रष्टुं सङ्कोचः अस्ति तथा चैट् मध्ये अथवा आङ्ग्लेनैव पृच्छन्तु इदानीं, यतोहि चिन्ता नास्ति। भाषा समस्याम् अहम् अवगच्छामि सम्यक्। यदि भाषा एव अत्र प्रतिबन्धकः मास्तु, प्रतिबन्धिका मास्तु इति। प्रायः 5 भाषाः अवगन्तुं शक्नोमि, किन्तु भाषणे संस्कृतं शक्यते, आङ्ग्लं तमिळ् कर्तुं शक्नोमि। इदानीं नास्ति चेत् अनन्तरमपि प्रेषयन्तु कृपया, तदपि शक्यते। अत्र एकं केन्द्रम् अस्ति, क्षम्यताम्, एकं केन्द्रम् अस्ति जेपी नगरे, सेण्टर् फॉर एन्शियण्ट् हिस्टरी एंड कल्चर इति। तत्र एतादृश अप्रकाशित पाण्डुलिपीनां प्रकाशनं कुर्वन्तः स्मः। प्राचीनग्रन्थेषु उदाहरणार्थं नारदशिल्पम् इति एकः अप्रकटितग्रन्थः केवलं तालपत्रेषु एव आसीत्। तत्र 3 मातृकाः सङ्गृह्य तस्य सानुवादप्रकाशनं कृतं 4 वर्षेभ्यः प्राक्। तत्र प्राचीन मयमतमानसारम् इत्यादीनां पूर्वमपि एकः ग्रन्थः सः प्रायः 500-1,000 वर्षेभ्यः प्राग् आसीत् इति। रफ्लि 1500 year old बुक् वक्तुं शक्यते। उत्तम इत्युक्ते अत्र ग्रामस्य व्यवस्था कथं, नगरस्य व्यवस्था कथं, तत्सर्वमपि अस्ति। मन्दिराणां विषये एव अस्ति इति तथा नास्ति प्राचीनवास्तुशास्त्रे। अनन्तरं गृहे आसन्दानां व्यवस्था, वातायनस्य निर्माणं कथं, तत्सर्वमपि अस्ति तस्मिन् पुस्तके। संस्कृतेनैव रचितं पुस्तकम्। एवं बहूनि सन्ति कार्याणि, अतः अत्र केन्द्रमपि अस्ति, बेङ्गलूरुस्थैः आगन्तुं शक्यते। अस्तु, तावदेव। धन्यवादः महोदय। इदानीं कोर्स् स्टाटिस्टिक्स् आङ्ग्लभाषया वदामि। So this is based on the analytics for the course. Screen share karo. The session was for about 8 days, 8 sessions with 8 hours of interaction, and total hours of video is around 8 hours, and the registered learners for this course were 174. And the average attendees over the period is 21.5. So this is the course statistics for this course. नकुल महोदय किमपि अस्ति वा? सः रेज हैंड कृतवन्तः। अनम्यूट कर्तुं शक्यते। आम्, नमस्ते। Just now you are uttered ancient in JP Nagar. Ancient
culture, and that name, and another also Prachina Shodha complete address I require. Okay, I'll send you a message, private message. धन्यवादः महोदय। इदानीं नागरत्न भगिनी कृपया द्वित्रयवाक्ये वदतु इति प्रार्थये। सर्वेभ्यः प्रणामः। विशिष्य आनंद महोदय स्वागतं प्रणमामि। मासं यावत् सर्वे मम वचनं श्रुतवन्तः, अतः अद्य विशेषतः मया वक्तव्यं नास्ति, तथापि वक्तुम् अवसरः दत्तः इत्यतः मम अनुभवः देवी मया संस्कृतभारत्यां महाविद्यालये एवं बहुषु प्रशिक्षणवर्गेषु एवं बहुत्र अध्यापनं कृतं। सर्वत्रापि क्रमः कश्चन भिन्नः अभवत्। अत्र विशिष्य व्योम पाठशालायां यः पाठः मया कृतः वस्तुतः पूर्वम् एवम् आसीत्, संगणकज्ञाः संस्कृतं न जानन्ति, संस्कृतज्ञाः संगणकं न जानन्ति इति। किन्तु प्रायः इदानीं वर्षत्रये कोरोना लाक्डौन् इत्यादिषु उभयोपि जानीतः इति एवं सामान्यतः व्यवस्था आगता। अतः वयमपि किञ्चित् कदाचित् मध्ये मम टेक्निकल प्रॉब्लम जातं स्यात्, अतः अहम् आदवेव वसुधा अत्र वेङ्कटसुब्रह्मण्य महोदयः, सौम्या भगिनी, विशेष श्वेता, वसुधा, महेश्वरी, एतान् सर्वान् अपि अहम् अभिनन्दामि। बहु धन्यवादं वदामि, यतः प्रतिदिनं लिंक प्रेष्यमाणम् आसीत्, अत्र ओपन् न भवति स्म, किन्तु अनन्तरं तु कक्षा प्रावर्तत, प्राचलत्। छात्राणाम् अनुभवः मया अद्य श्रोतव्यः, किन्तु मम अत्र काचित् तृप्तिः अस्ति यत् अनेन माध्यमेन व्योम पाठशालायाम् इदं प्रथमवारम् अहं पाठनं कृतवती। मम इष्टम् आसीत्, यद्यपि मया साहित्यशास्त्रम् अधीतं, किन्तु अत्र सुभाषितानि स्युः अथवा पुराणानि किमपि स्यात्, नाम यथा एकमेव अहमपि वक्तुम् इच्छामि। आनन्द महोदयेन यदुक्तं चतस्रः परीक्षाः भवन्ति, अत्रापि इदानीं सामान्यतः संस्कृतभारत्याम् अत्रैव बहवः छात्राः कोविड समाप्त कोविदाः सन्ति, अग्रे न गच्छति, विच्छित्तिः भवति इति सत्यं। तदर्थं सर्वैः अपि अग्रे गन्तव्यं, तेन सम्यक् मार्गः दर्शितः छात्राणाम् उपयोगाय भवतु इति एकं। तेन यथा उक्तं शास्त्ररचना इति बहुनां कष्टं स्यात्, किन्तु असाध्यं किमपि नास्ति इति यद्वयं वदामः। अतः यदि प्रयत्ने क्रियेत तर्हि कृते सति किं न सिद्ध्यति। अतः अस्माकम् अपि अत्र संस्कृतभारत्यां सम्भाषणतः शास्त्रपर्यन्तम् इति लक्ष्यम् अस्ति। अत्रापि व्योम मध्ये संस्कृतं, संस्कृतिः, संस्कारः इति एवम् एतेषां लक्ष्यम् अस्ति। एतत् बहु सम्यक् अस्ति। वस्तुतः मम अत्र आश्चर्यम् अभवत्, 50 सहस्राधिक छात्राः अत्र रिजिस्टर् कृता, नाम अस्यां कक्षायाम् इति न आहत्य, तन्नाम देशे विश्वे जनाः संस्कृतम् इच्छन्ति, पठितुम् इच्छन्ति, तत्र यत् ज्ञानम् अस्ति ज्ञातुम् इच्छन्ति, परन्तु ततोपि अग्रे गन्तव्यमिति सर्वेषामपि आशा अपेक्षा वर्तते। इदानीं यानि सुभाषितानि मया अत्र अस्यां कक्षायां पाठितानि अत्यन्तं सुन्दराणि मया एव चितानि आसन्। अतः वयं यत् पठामः अथवा यत् किमपि ज्ञानं प्राप्नुमः तत् केवलं पुस्तकस्थं न स्यात्, तस्य प्रयोजनम् अस्माकं जीवने स्यात् अग्रे इत्येव। कश्चन विनोदाय वदति स्म, इदानीं किमस्ति, या विद्या सा विमुक्तये इति वयं शृणुमः, किन्तु या विद्या सा नियुक्तये इति तन्मात्रं न भवेत्। नियुक्ते इत्युक्ते अपॉइंटमेंट,
वयं डिग्री प्राप्नुमः, पठामः, कुत्रापि जॉब प्राप्नुमः, सो तत्र नियुक्तिः भवति। अतः नियुक्तिः अपि अपेक्षिता, जीवनं तु करणीयम् अस्माभिः, लौकिकं जीवनम्। अतः या विद्या सा विमुक्तये इति तदपि चिन्तयन्तः तज्ज्ञानम् आत्मनि वयं साक्षात्कारं कुर्वन्तः अग्रे गच्छेम इति। तत्र अद्य अवसरः प्राप्तः, तद् अन्तिमदिनम् इत्यतः अहं वदामि, श्रीनिवास महोदयः वा कः इति अहं न स्मरामि, नमः इति पदं मया तत्र पाठनसमये अव्ययम् इति मात्रं लिखितम् आसीत्, किन्तु तद् उभयमपि अस्ति इति अद्य अहं उक्त्वा समापयितुम् इच्छामि। नमः नमसि नमांसि इति नपुंसकलिङ्गेपि अस्ति, किन्तु अव्ययमपि अस्ति, उभयता अपि अस्ति तत्र कोशे। यथा भूयांसि नमांसि इति एवं प्रयोगः अस्ति, अव्ययमपि वर्तते। तद् ह्यः अहं तावद् वक्तुं न शक्तवती, प्रायः अन्तिम कक्षायाः अन्तिमभागे, अतः तद् अद्य आहत्य अहम् अत्र सन्तोषम् अनुभूतवती अस्यां कक्षायाम् अध्यापनं कृत्वा। छात्राणाम् अनुभवाः श्रोतव्याः। आहत्य व्योमा टीम्, व्योमा गणः अस्ति, सर्वेभ्यः धन्यवादं वक्तुम् इच्छामि अवसरं दत्तवन्तः। विशिष्य वेङ्कटसुब्रह्मण्यं महोदयः अत्र प्रायः नास्ति, सः, तस्मै अपि मम कृतज्ञता समाप्य विस्तरेण विरमामि। धन्यवादः भगिनी। इदानीं कोर्स असेसमेंट विषये किञ्चित् वक्तुम् इच्छामि। CBT कंप्यूटर बेस्ड असेसमेंट भवति। कदा इत्युक्ते 22nd to 24th सेप्टेम्बर् भवति। ऑनलाइन मध्ये एव भवति। तत्सर्वं ईमेल द्वारा प्रेषयिष्यामि। असेसमेंट विषये श्वेता भगिनी च ईमेल मध्ये प्रेषयति सा। इदानीं participants, learners, if you have anything to share about the course, the feedback, you're most welcome. How did you feel joining this course? You can share your experience. Whoever is Sharma. एका प्रश्नः अस्ति, प्रष्टुं शक्नोमि वा? अवश्यम्। नमः इति पदम् अव्ययमपि अस्ति, नमः नमसि नमांसि अपि अस्ति। तर्हि ते नमांसि नमांसि ते इति वक्तुं शक्नोमि वा भगिनी? नाम भवते नमस्काराः इति इत्यर्थे इति खलु। ते इत्युक्ते तुभ्यम् इति इत्यर्थे वा? आम् आं माता। सः तौ ते न खलु। न न न तुभ्यं। सम्यक्। तदेव रूढिः, तावदेव। अधिक वार्तालापे अधिकं न वदामः इत्यतः तथा अस्माकं भाति। नमः नमसि नमांसि नमांसिते इति वक्तुं शक्नुमः तर्हि। शक्यते। अत एव पण्डिताः बहुधा मया श्रूयते भूयांसि नमांसि इति तत्र कथनं श्रूयते। अस्ति शुद्धं। धन्यवादः। अस्तु माता, धन्यवादः माता। कृपया ये न उक्तवन्तः, अहमपि भवताम् अनुभवं श्रोतुम् इच्छामि। ये न भाषितवन्तः अतिपर्यन्तं किञ्चित् स्वानुभवं वदन्ति चेत् वरम् इति अहं वक्तुम् इच्छामि। वदामि वा? महोदय। वदतु महोदय। नमस्काराः महोदये। भवती अद्यतन 25 सुभाषितानि पाठितवती। भवत्याः पाठनशैली अद्वितीया अस्ति। एकैकस्य सुभाषितस्य प्रतिपदार्थम् अन्वयम् तात्पर्यम् अति सरला संस्कृतभाषायां विवृणवती, यत् मादृशाः अल्प संस्कृतज्ञानाः अपि पूर्णतया सुभाषितस्य अर्थम् अवगन्तुं शक्नुवन्ति।
शक्नुवन्ति। सर्वापि 25 सुभाषितानि अपि मानवस्य जीवनमौल्यं वर्धनार्थं संस्कृतज्ञानार्जनार्थं च उपयुक्तं भवति। अस्माकं संशयात्मकप्रश्नानां समाधानं वयम् अवगन्तुमर्ह रीत्या भवति। सहनया हसन्मुखी भूत्वा दत्तवती। मध्ये मध्ये व्याकरणांशान् अपि बोधितवती। इतोपि सुभाषितानि संगृह्य कृपया कक्षाम् अनुवर्तयन्तु इति वयम् आशास्महे, प्रार्थयामहे च। अस्मिन् वाक्येषु लोपदोषाः सन्ति चेत् कृपया क्षम्यताम्। धन्यवादाः। धन्यवादः महोदय। अन्ये सीतारामन् महोदय। सर्वेभ्यः नमस्काराः। मम नाम सीतारामः। अहं बेङ्गलूरुनगरे वसामि। इयं कक्षा बहु सम्यक् आसीत्। सुभाषितनिधि पार्ट् 2 डॉक्टर नागरत्न हेगडे महोदये चालितवती। पूर्वम् अहं डॉक्टर शोभा वासुक्याः सुभाषितवर्गं योजितवान्। बहु सम्यक् आसीत्। ततः परम् अहं सुभाषितविषये बहु मम इच्छा आसीत्। ततः अहं अत्र योजितवान्। हेगडे महोदये अत्यन्तं सरलतया सुभाषितानि वर्णितवती, विवरणं दत्तवती। सुभाषितानि सर्वाणि बहु सरलानि आसीत्। अहं कौमुदस्तरे वा शिष्टस्तरे वा अहं पठितवान्। सर्वाणि सुभाषितानि अहं पठितवान् अस्मि। किन्तु अहं मम आशा अस्ति संस्कृतभाषा श्रवणस्य मम बहु आशा आसीत्। अतः हेगडे महोदये अत्यन्तं सरलतया स्फुटतया सुन्दर मनोहरम् आसीत्। बहु आनन्दम् अनुभूतवान्। मम बहु धन्यवादाः। परं व्योमा संस्कृत पाठशाला कृते अपि मम बहु धन्यवादाः। धन्यवादः महोदय। Anybody else? If you want to share your experience, you can raise your hand. Achyut Mahodaya. नमस्ते भगिनी। नमस्ते। मम नाम अच्युतः। अहं बेङ्गलूरुनगरे वसामि। प्रतिनित्यं सुभाषितं पठितुम् अहं तरगतिं पठामि। अतः नागरत्न हेगडे महोदये अद्भुतमेव सरलभाषायाम् अपि अद्य अस्माकं समस्तजनेभ्यः अपि सरलभाषे संस्कृत प्रतिनित्य संस्कृतं वदानि हेतुं समस्तजनेभ्यः अपि सुभाषितानि अस्माकं जीवने अपि बहु उपयुक्तः। अतः प्रतिनित्यं समस्तजनेभ्यः अपि सुभाषितं पठितुं प्रतिनित्यं सुभाषितानि उपयुक्तः अस्ति। अतः अद्य अनेक भाषायाम् अपि सुभाषितानि प्रस्तुतः समस्तः जनेभ्यः अपि संस्कृतविषये कर्तुं हेतुं प्रार्थयामि। धन्यवादः महोदय। जयराम महोदय। सर्वेभ्यः मम नमस्काराः। मम नाम जयरामः। अहं लण्डन् नगरे वसामि।
लण्डन् UK नगरे वसामि। एकस्मिन् वाक्ये एव अहं वदामि। नागरत्ना हेगडे भवत्याः सुभाषितानि पाठः अतिसम्यक्। बहवः धन्यवादाः। नमस्कारः। धन्यवादः महोदय। धन्यवादाः महोदय। कृपया अन्येपि वदन्तु ये न उक्तवन्तः। भाषा समस्या इति न चिन्त्यतां, दोषाः भवन्तु नाम सम्भाषणे कः अनुभवः इति अन्येपि किञ्चित् वदन्ति चेत् उत्तमम् इति अहं चिन्तयामि। काचित् अस्ति राधिका भगिनी अद्य अस्ति वा? जननी हरिहरन् महोदय। पूङ्गडि हरिहरन्। अहं पूङ्गडि हरिहरन्। सर्वेषां नमस्कारः। अहं किञ्चित् जानामि संस्कृते वदतु। शिक्षिका सम्यक् पाठितवती। विद्याधनस्य महत्त्व, उत्तमजनस्य लक्षणं, शीलस्य महत्त्व, परोपकारविषयम् इति तादृशविषयान् पाठितवती। तत् व्योमा पाठशालायां कृते मम धन्यवादः। शिक्षिकायाः मम धन्यवादः। क्षम्यतां क्षम्यतां। धन्यवादः। धन्यवादः भगिनी। वयमेकं फीड्बैक् फार्म् अपि प्रेषयामि। तन्मध्ये भवतः अनुभवं वक्तुं शक्यते। एच आन्तं सुभाषितप्रक्रमे उपस्थाय सर्वेभ्यः धन्यवादान् व्याहरामि। अनंत महोदय, धन्यवादः। अद्य आगतवतेभ्यः सर्वेभ्यः धन्यवादाः। नागरत्ना भगिनी धन्यवादः। शान्तिमन्त्रेण समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांतिः। राम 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 सर्वेभ्यः। पुनर्मिलामः। धन्यवादः। सर्वेभ्यः धन्यवादः।